श्री शिवपार्वती स्तोत्र। शक्तिस्वरूपे सर्वेषां सर्वाधारे गुणाश्रये सदा शङ्करयुक्ते च पतिं देहि नमोऽस्तु ते। सृष्टिस्थ्यन्तरूपेण सृष्टिस्थ्यन्तरूपिणी सृष्टिस्थ्यन्तबीजानां बीजरूपे नमोऽस्तु ते। हे गौरीपतिमर्मज्ञे प्रतिव्रतपरायणे पतिव्रते पतिरते पतिं देहि नमोऽस्तु ते। सर्वमङ्गलमङ्गल्ये सर्वमङ्गलसंयुते सर्वमङ्गलबीजे च नमस्ते सर्वमङ्गले। सर्वप्रिये सर्वबीजे सर्व अशुभविनाशिनी सर्वेशे सर्वजनके नमस्ते शङ्करप्रिये। परमात्मस्वरूपे च नित्यरूपे सनातनी साकारे च निराकारे सर्वरूपे नमोऽस्तु ते। सुतृष्णेच्छा दया श्रद्धा निद्रा तन्त्रा स्मृति क्षमा एतास्तव कला सर्वाः नारायणी नमोऽस्तु ते। लज्जा मेधा तुष्टिपुष्टि शान्ति सम्पत्तिवृद्धया एतास्तव कला सर्वाः सर्वरूपे नमोऽस्तु ते। दृष्टादृष्टस्वरूपे च तयोर्बीजफलप्रदे सर्वानिर्वचनीये च महामाये नमोऽस्तु ते। शिवे शंकर सौभाग्य युक्ते सौभाग्यदायिनी हरिं कान्तं च सौभाग्यं देहि देवी नमोऽस्तु ते। स्तोत्रणानेन यः स्तुत्वा समाप्ति दिवसे शिवां नमन्ति परया भक्त्या तालभन्ति हरिं पतिम्। इह कान्तसुखं भुक्त्वा पतिं प्राप्य परात्परं दिव्यं स्यन्दनमारुह्य यान्त्यन्ते कृष्णसन्निधिम्। शक्तिस्वरूपे सर्वेषां सर्वाधारे गुणाश्रये सदा शङ्करयुक्ते च पतिं देहि नमोऽस्तु ते। सृष्टिस्थ्यन्तरूपेण सृष्टिस्थ्यन्तरूपिणी सृष्टिस्थ्यन्तबीजानां बीजरूपे नमोऽस्तु ते। हे गौरीपतिमर्मज्ञे प्रतिव्रतपरायणे पतिव्रते पतिरते पतिं देहि नमोऽस्तु ते। सर्वमङ्गलमङ्गल्ये सर्वमङ्गलसंयुते सर्वमङ्गलबीजे च नमस्ते सर्वमङ्गले। सर्वप्रिये सर्वबीजे सर्व अशुभविनाशिनी सर्वेशे सर्वजनके नमस्ते शङ्करप्रिये। परमात्मस्वरूपे च नित्यरूपे सनातनी साकारे च निराकारे सर्वरूपे नमोऽस्तु ते। सुतृष्णेच्छा दया श्रद्धा निद्रा तन्त्रा स्मृति क्षमा एतास्तव कला सर्वाः नारायणी नमोऽस्तु ते। लज्जा मेधा तुष्टिपुष्टि शान्ति सम्पत्तिवृद्धया एतास्तव कला सर्वाः सर्वरूपे नमोऽस्तु ते। दृष्टादृष्टस्वरूपे च तयोर्बीजफलप्रदे सर्वानिर्वचनीये च महामाये नमोऽस्तु ते। शिवे शंकर सौभाग्य युक्ते सौभाग्यदायिनी हरिं कान्तं च सौभाग्यं देहि देवी नमोऽस्तु ते। स्तोत्रणानेन यः स्तुत्वा समाप्ति दिवसे शिवां नमन्ति परया भक्त्या तालभन्ति हरिं पतिम्। इहिकान्तसुखं भुक्त्वा पतिं प्राप्य परात्परं दिव्यं स्यन्दनमारुह्य यान्त्यन्ते कृष्णसन्निधिम्। शक्तिस्वरूपे सर्वेषां सर्वाधारे गुणाश्रये सदा शङ्करयुक्ते च पतिं देहि नमोऽस्तु ते। सृष्टिस्थ्यन्तरूपेण सृष्टिस्थ्यन्तरूपिणी सृष्टिस्थ्यन्तबीजानां बीजरूपे नमोऽस्तु ते। हे गौरीपतिमर्मज्ञे प्रतिव्रतपरायणे पतिव्रते पतिरते पतिं देहि नमोऽस्तु ते। सर्वमङ्गलमङ्गल्ये सर्वमङ्गलसंयुते सर्वमङ्गलबीजे च नमस्ते सर्वमङ्गले। सर्वप्रिये सर्वबीजे सर्व अशुभविनाशिनी सर्वेशे सर्वजनके नमस्ते शङ्करप्रिये। परमात्मस्वरूपे च नित्यरूपे सनातनी साकारे च निराकारे सर्वरूपे नमोऽस्तु ते। सुतृष्णेच्छा दया श्रद्धा निद्रा तन्त्रा स्मृति क्षमा एतास्तव कला सर्वाः नारायणी नमोऽस्तु ते। लज्जा मेधा तुष्टि पुष्टि शान्ति सम्पत्ति वृद्धया एतास्तव कला सर्वाः सर्वरूपे नमोऽस्तु ते। दृष्टादृष्टस्वरूपे च तयोर्बीजफलप्रदे सर्वानिर्वचनीये च महामाये नमोऽस्तु ते। शिवे शङ्कर सौभाग्य युक्ते सौभाग्यदायिनी हरिं कान्तं च सौभाग्यं देहि देवी नमोऽस्तु ते। स्तोत्रणानेन यः स्तुत्वा समाप्ति दिवसे शिवां नमन्ति परया भक्त्या तालभन्ति हरिं पतिम्। इहिकान्तसुखं भुक्त्वा पतिं प्राप्य परात्परं दिव्यं स्यन्दनमारुह्य यान्त्यन्ते कृष्णसन्निधिम्। शक्तिस्वरूपे सर्वेषां सर्वाधारे गुणाश्रये सदा शङ्करयुक्ते च पतिं देहि नमोऽस्तु ते। सृष्टिस्थ्यन्तरूपेण सृष्टिस्थ्यन्तरूपिणी सृष्टिस्थ्यन्तबीजानां बीजरूपे नमोऽस्तु ते। हे गौरीपतिमर्मज्ञे प्रतिव्रतपरायणे पतिव्रते पतिरते पतिं देहि नमोऽस्तु ते। सर्वमङ्गलमङ्गल्ये सर्वमङ्गलसंयुते सर्वमङ्गलबीजे च नमस्ते सर्वमङ्गले। सर्वप्रिये सर्वबीजे सर्व अशुभविनाशिनी सर्वेशे सर्वजनके नमस्ते शङ्करप्रिये। परमात्मस्वरूपे च नित्यरूपे सनातनी साकारे च निराकारे सर्वरूपे नमोऽस्तु ते। सुतृष्णेच्छा दया श्रद्धा निद्रा तन्त्रा स्मृति क्षमा एतास्तव कला सर्वाः नारायणी नमोऽस्तु ते। लज्जा मेधा तुष्टि पुष्टि शान्ति सम्पत्ति वृद्धया एतास्तव कला सर्वाः सर्वरूपे नमोऽस्तु ते। दृष्टादृष्टस्वरूपे च तयोर्बीजफलप्रदे सर्वानिर्वचनीये च महामाये नमोऽस्तु ते। शिवे शंकर सौभाग्य युक्ते सौभाग्यदायिनी हरिं कान्तं च सौभाग्यं देहि देवी नमोऽस्तु ते। स्तोत्रणानेन यः स्तुत्वा समाप्ति दिवसे शिवां नमन्ति परया भक्त्या तालभन्ति हरिं पतिम्। इह कान्तसुखं भुक्त्वा पतिं प्राप्य परात्परं दिव्यं स्यन्दनमारुह्य यान्त्यन्ते कृष्णसन्निधिम्। शक्तिस्वरूपे सर्वेषां सर्वाधारे गुणाश्रये सदा शङ्करयुक्ते च पतिं देहि नमोऽस्तु ते। सृष्टिस्थ्यन्तरूपेण सृष्टिस्थ्यन्तरूपिणी सृष्टिस्थ्यन्तबीजानां बीजरूपे नमोऽस्तु ते। हे गौरीपतिमर्मज्ञे प्रतिव्रतपरायणे पतिव्रते पतिरते पतिं देहि नमोऽस्तु ते। सर्वमङ्गलमङ्गल्ये सर्वमङ्गलसंयुते सर्वमङ्गलबीजे च नमस्ते सर्वमङ्गले। सर्वप्रिये सर्वबीजे सर्व अशुभविनाशिनी सर्वेशे सर्वजनके नमस्ते शङ्करप्रिये। परमात्मस्वरूपे च नित्यरूपे सनातनी साकारे च निराकारे सर्वरूपे नमोऽस्तु ते। सुतृष्णेच्छा दया श्रद्धा निद्रा तंत्रा स्मृति क्षमा एतास्तव कला सर्वाः नारायणी नमोऽस्तु ते। लज्जा मेधा तुष्टि पुष्टि शांति संपत्ति वृद्धया एतास्तव कला सर्वाः सर्वरूपे नमोऽस्तु ते। दृष्टादृष्टस्वरूपे च तयोर्बीजफलप्रदे सर्वानिर्वचनीये च महामाये नमोऽस्तु ते। शिवे शंकर सौभाग्य युक्ते सौभाग्यदायिनी हरिं कान्तं च सौभाग्यं देहि देवी नमोऽस्तु ते। स्तोत्रणानेन यः स्तुत्वा समाप्ति दिवसे शिवां नमन्ति परया भक्त्या तालभन्ति हरिं पतिम्। इह कान्तसुखं भुक्त्वा पतिं प्राप्य परात्परं दिव्यं स्यन्दनमारुह्य यान्त्यन्ते कृष्णसन्निधिम्। शक्तिस्वरूपे सर्वेषां सर्वाधारे गुणाश्रये सदा शङ्करयुक्ते च पतिं देहि नमोऽस्तु ते। सृष्टिस्थ्यन्तरूपेण सृष्टिस्थ्यन्तरूपिणी सृष्टिस्थ्यन्तबीजानां बीजरूपे नमोऽस्तु ते। हे गौरीपतिमर्मज्ञे प्रतिव्रतपरायणे पतिव्रते पतिरते पतिं देहि नमोऽस्तु ते। सर्वमङ्गलमङ्गल्ये सर्वमङ्गलसंयुते सर्वमङ्गलबीजे च नमस्ते सर्वमङ्गले। सर्वप्रिये सर्वबीजे सर्व अशुभविनाशिनी सर्वेशे सर्वजनके नमस्ते शङ्करप्रिये। परमात्मस्वरूपे च नित्यरूपे सनातनी साकारे च निराकारे सर्वरूपे नमोऽस्तु ते। सुतृष्णेच्छा दया श्रद्धा निद्रा तंत्रा स्मृति क्षमा एतास्तव कला सर्वाः नारायणी नमोऽस्तु ते। लज्जा मेधा तुष्टि पुष्टि शांति संपत्ति वृद्धया एता। देशास्तव कला सर्वाः सर्वरूपे नमोऽस्तु ते। दृष्टादृष्टस्वरूपे च तयोर्बीजफलप्रदे सर्वानिर्वचनीये च महामाये नमोऽस्तु ते। शिवे शंकर सौभाग्य युक्ते सौभाग्यदायिनी हरिं कान्तं च सौभाग्यं देहि देवी नमोऽस्तु ते। स्तोत्रणानेन यः स्तुत्वा समाप्ति दिवसे शिवां नमन्ति परया भक्त्या तालभन्ति हरिं पतिम्। इह कान्तसुखं भुक्त्वा पतिं प्राप्य परात्परं दिव्यं स्यन्दनमारुह्य यान्त्यन्ते कृष्णसन्निधिम्। शक्तिस्वरूपे सर्वेषां सर्वाधारे गुणाश्रये सदा शङ्करयुक्ते च पतिं देहि नमोऽस्तु ते। सृष्टिस्थ्यन्तरूपेण सृष्टिस्थ्यन्तरूपिणी सृष्टिस्थ्यन्तबीजानां बीजरूपे नमोऽस्तु ते। हे गौरीपतिमर्मज्ञे प्रतिव्रतपरायणे पतिव्रते पतिरते पतिं देहि नमोऽस्तु ते। सर्वमङ्गलमङ्गल्ये सर्वमङ्गलसंयुते सर्वमङ्गलबीजे च नमस्ते सर्वमङ्गले। सर्वप्रिये सर्वबीजे सर्व अशुभविनाशिनी सर्वेशे सर्वजनके नमस्ते शङ्करप्रिये। परमात्मस्वरूपे च नित्यरूपे सनातनी साकारे च निराकारे सर्वरूपे नमोऽस्तु ते। सुतृष्णेच्छा दया श्रद्धा निद्रा तंत्रा स्मृति क्षमा एतास्तव कला सर्वाः नारायणी नमोऽस्तु ते। लज्जा मेधा तुष्टि पुष्टि शांति संपत्ति वृद्धया एतास्तव कला सर्वाः सर्वरूपे नमोऽस्तु ते। दृष्टादृष्टस्वरूपे च तयोर्बीजफलप्रदे सर्वानिर्वचनीये च महामाये नमोऽस्तु ते। शिवे शंकर सौभाग्य युक्ते सौभाग्यदायिनी हरिं कान्तं च सौभाग्यं देहि देवी नमोऽस्तु ते। स्तोत्रणानेन यः स्तुत्वा समाप्ति दिवसे शिवां नमन्ति परया भक्त्या तालभन्ति हरिं पतिम्। इह कान्तसुखं भुक्त्वा पतिं प्राप्य परात्परं दिव्यं स्यन्दनमारुह्य यान्त्यन्ते कृष्णसन्निधिम्।